तर्हि किमुक्तम् अभवत् इति चेत् अस्माकम् अकुशलं भवितुमेव नार्हति किन्तु इति उक्तवन्तः सन्ति। किन्तु किम् इति चेत् सर्वं कुशलमेव अकुशलं भवितुमेव नार्हति किन्तु लोके एका नगरी अस्ति। का नगरी? अग्रिमश्लोके वदन्ति अस्ति प्रशस्तविभवैः विबुधैरलङ्घ्या लङ्केति नाम रजनीचर राजधानी माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति। पदविभागं करोमि। अस्ति प्रशस्तविभवैः विबुधैः अलङ्घ्य लङ्का इति नाम रजनीचरराजधानी माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति। सर्वं कुशलं समीचीनं किन्तु लोके एका नगरी अस्ति। का नाम नगरी इति चेत् लङ्का नाम नगरी अस्ति। लङ्केति नाम लङ्का इति नाम लङ्केति नाम सा नाम नगरी रजनीचरराजधानी। रजनीचरः राक्षसाः। इदानीं वयं सर्वेपि प्रायः रजनीचराः एव न वा? अधिकं कार्यं रात्रौ एव भवति अस्माकं। रजनीचराः स्मः। वस्तुतः रात्रौ शयनं करणीयं। राक्षसाः रात्रौ सञ्चरन्ति। अतः ते रात्रिञ्चराः रात्रिचराः रजनीचराः इति ते कथ्यन्ते। रजनीचराणां राक्षसानाम् एका राजधानी अस्ति। सा कीदृशी राजधानी इति चेत् समस्तविभवैः विबुधैः अलङ्घ्य। समस्तं वैभवं तत्र अस्ति। विभवाः सम्पत्तयः तत्र सन्ति। तादृशसम्पत्तिभिः समस्तविभवैः विबुधैः अपि अलङ्घ्य। सम्पदां विषये देवाः अपि तस्य लङ्घनं कर्तुं न शक्नुवन्ति। लङ्घनं नाम तस्य अतिक्रमणं कर्तुं न शक्नुवन्ति। देवानां समीपे सम्पत् अस्ति किन्तु राक्षसानां समीपे तावती सम्पत्तिः अस्ति यां सम्पत्तिम् अतिशेतुं देवाः अपि न शक्नुवन्ति। अतः विबुधैः अपि लङ्घयितुम् अशक्य अतिक्रान्तुम् अशक्य तादृशैः विभवैः विबुधैः अपि अलङ्घ्य तादृशी नगरी। पुनः एकं वैशिष्ट्यं वदति माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति। तेजस्त्रयम् इति लोके प्रसिद्धमस्ति। सूर्यः चन्द्रः अग्निः। तेजस्त्रयं सूर्यः चन्द्रः अग्निः अत्यन्तं प्रकाशं ददाति। सूर्यस्य प्रकाशः न्यूनः वा? नास्ति। चन्द्रस्यापि प्रकाशः अस्ति एव शुक्लपक्षे। तथैव अग्निः तेजस्त्रयमस्ति। किन्तु इदानीं लङ्कायां गृहाणि कीदृशानि सन्ति इति चेत् यस्यां लङ्कायां माणिक्यमन्दिरभुवः मन्दिराणि सर्वाणि अपि तत्र इष्टिकारूपेण कानि स्थापितानि सन्ति इति चेत् माणिक्यानि। अतः सर्वाणि माणिक्यमन्दिराणि सन्ति। माणिक्यमन्दिराणां भूमयः मन्दिरभूमिः अस्ति किल? गृहभूमिः इत्युच्यते गृहस्य पुरतः विद्यमानभागः। माणिक्यमन्दिरभुवां ततः महांसि बहिरागच्छति। महांसि नाम तेजांसि प्रकाशाः। महस् इति शब्दः सकारान्तशब्दः।
महसां प्ररोहाः आगच्छन्ति। प्ररोहः नाम अंकुराः, प्रकाशानाम् अंकुराः ततः आगच्छन्ति। प्रत्येकं गृहस्य भूमितः प्रकाशः बहिरागच्छति एव आगच्छति। माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजसाम् अंकुरैः, तेजांसि बहिरागच्छन्ति, तेषाम् अंकुराः, अंकुरा बड्स् इति वदन्ति वा, तेषाम् अंकुरैः इदानीं किं जातमस्ति इति चेत् लोके तेजस्त्रयं प्रसिद्धमस्ति, किन्तु तेजस्त्रयस्य इदानीं दिनदीपदशा। इदानीं सूर्यस्य महान् प्रकाशः अस्ति, इदानीं किन्तु ट्यूब्लैट् अस्ति, एषः ट्यूब्लैट् बहु प्रकाशं ददाति, किन्तु दिने सूर्यस्य पुरतः दिनदीपः अस्ति चेत् न प्रकाशते। अतः इदानीं तेजस्त्रयमपि इदानीं लङ्कायाः गृहाणि सन्ति किल, तेषां पुरतः दिनदीपाः इव। दिनस्य दीपाः यथा न प्रकाशन्ते तद्वत् सूर्यः वा चन्द्रः वा अग्निः वा इदानीं निष्प्रभाः सन्ति। अतः तेजस्त्रयाय सूर्य चन्द्र अग्नीनां कीदृशीं दशां कल्पयन्ति? दिनदीपदशां। दिने ज्वलतः दीपस्य अवस्थां दिशन्ति कल्पयन्ति, दिशन्ति कल्पयन्ति। एवं तेजस्त्रयाय दिनदीपदशां कल्पयन्ति लङ्कानामनगरी अस्ति। कथं कल्पयति इति चेत् माणिक्यमन्दिरभुवां महसां प्ररोहैः। सर्वाणि गृहाणि माणिक्यैः निर्मितानि, माणिक्यमन्दिराणि सन्ति। अतः माणिक्यमन्दिरभुवां नाम भूमीनां तत्र जातानां महसां तेजसां प्ररोहैः अंकुरैः तेजस्त्रयाय सूर्य चन्द्र अग्नीनां कृते दिनदीपदशां, दिने ज्वलतः दीपस्य दशां दिशन्ति कल्पयन्ति। लङ्का नाम रजनीचराणां राजधानी नगरी अस्ति। सर्वे शब्दाः ज्ञाताः वा? विबुधैरलङ्घ्य, विबुधाः देवाः, अमराः देवाः, विबुधाः अमर्त्याः सर्वे देवाः। लङ्घयितुं न शक्यते, ते एकदम ओवर्कम् कर्तुं न शक्नुवन्ति, ततोपि अधिकम् अस्माकम् अस्ति इति वक्तुं न शक्नुवन्ति। ते लङ्घनं कर्तुं न शक्नुवन्ति, ततोपि अधिकम् इति। समस्तविभवैः विबुधैः देवैः, विबुधाः देवाः, धनिक न देवाः, गाड्स्, देवेन्द्र अग्नि माते सर्वे विबुधाः देवाः। तादृशविबुधैः अनन्या लङ्का नाम रजनीचर राजधानी अस्ति। प्रश्नः भवत्वा? सर्वं कुशलं, किन्तु लङ्का इति काचित् नगरी अस्ति। सा नगरी अत्यन्तं श्रीमती नगरी, धनसम्पत्तिसहिता नगरी अस्ति। तत्रत्यां सम्पदम् अतिशेतुं देवाः अपि न शक्नुवन्ति, तादृशी नगरी अस्ति। सर्वाणि गृहाणि माणिक्यमन्दिराणि सन्ति। ततः यानि तेजांसि जायन्ते तेषां तेजसां पुरतः सूर्य अग्निचन्द्राः एते सर्वे दिनदीपाः निष्प्रभाः भवन्ति। पठामः एकवारम्। अस्ति प्रशस्तविभवैः विबुधैरलङ्घ्य लङ्केति नाम रजनीचर राजधानी। माणिक्यमन्दिरभुवां महसां प्ररोहैः तेजस्त्रयाय दिनदीपदशां दिशन्ति। सर्वं कुशलं, किन्तु लङ्का इति एका नगरी अस्ति इत्युक्ते किं? केवलं न। नेक्स्ट् वाक्यमस्ति। किं वाक्यमस्ति इति चेत् तत्र एकः राक्षसः अस्ति। येनां पुराणनगरीं नगरीति सालां सालाभिरामभुजनिर्जित यक्षराजः येलाभिभूतजगतां रजनीचराणां राजाचिरादवति
राजा चिरादवति रावणनामधेयः येनां पुराणनगरी नगरीति साला सालाभिरामभुजनिर्जितयक्षराजः हेलाभिभूतजगतां रजनीचराणां राजा चिरात् अवति रावणनामधेयः. सो लंका इति नगरी अस्ति. तां लंका नामक नगरी चिरात् कश्चन अवति. चिरात् दीर्घकालात्. अचिरात् नाम शीघ्र, चिरात् नाम दीर्घकालात्. चिरा रावणनामधेयः कश्चन अवति रक्षति. अवरक्षणे इति धातुः. रावणः इति एकः राक्षसः अस्ति. सः राक्षसः लङ्कानगरीम् अवति, रक्षति. कां नगरी? येनां नगरी. लङ्का इति नगरी अस्ति इति पूर्वतनश्लोके उक्तमस्ति. येनां नगरी. सा कीदृशी नगरी इति चेत् पुराणनगरी. पुराण नाम अतीव पुरातननगरी. नूतनतया बिल्ड् कृतं नास्ति. पुराणनगरी अस्ति. येनां पुराणनगरी. पुनः एकं विशेषणमस्ति. नगरी इति साला. शब्दं पश्यन्तु. एषा पुराणनगरी अस्ति. पुराणनगरी नगरी इति साला. अस्य नगरस्य साला. साला नाम कः अर्थः इति चेत् प्राकारभित्तिः, काम्पौण्ड् वाल्. साला इति एकः शब्दः. स साला कीदृशी अस्ति इति चेत् नगरीतिः अस्ति. नगः नाम कः अर्थः? न गच्छति इति नगः एकत्रैव तिष्ठति. कः? पर्वतः. नगरीति साला. यस्य नगरस्य प्राकारः पर्वतसदृशः अस्ति. लङ्कानगरस्य अन्तः यः कोऽपि प्रवेष्टुं न शक्नोति. अत्यन्तं सुरक्षितं नगरम् आसीत्. हनुमान् अपि अत्यन्तं बहु कष्टेन सः गत्वा अतीव लघु आकारं धृत्वा सः पृषदापुरूपम् इति वाल्मीकिरामायणे लिखति. कश्चन बिडालः अस्ति. तत्सदृशम् आकारं प्राप्य कष्टेन हनुमान् क्रान्तवान्. अन्य कोऽपि अन्तः प्रवेष्टुमेव न शक्नोति. किमर्थमिति चेत् तत्र साला नाम प्राकारवेष्टनं कीदृशमस्ति इति चेत् नगरीति पर्वतसदृशं. पर्वतसदृशप्राकारसहितां नगरीति साला. रीति क्रमः सदृशम् इत्यर्थः. किं रीति? नगरी. पर्वतसदृशप्राकारसहितां तां पुराणनगरी लङ्कां रावणः नाम राजा चिरात् अवति. रावणः कीदृशः इति चेत् अत्र पश्यन्तु. श्लोकस्य वैशिष्ट्यं येनां पुराणनगरीम् इत्युक्तः. अग्रिमशब्दः नगरी इति आरम्भः भवति. नगरी इति सालाम् इत्युक्तः. तत्र साला इत्यस्ति. अग्रिमशब्दस्य आरम्भः सालाभिरामभुजनिर्जितयक्षराजः. अतः रावणः कीदृशः इति चेत् निर्जितयक्षराजः. यक्षराजं जितवान् अस्ति सः. यक्षराजः कः? कुबेरः. वस्तुतः रावणः तथैव कुबेरः द्वौ अपि भ्रातरौ. कुबेरः प्रथमम् उत्पन्नः. लङ्कानगरं वस्तुतः तस्य. किन्तु अनन्तरं रावणः किं कृतवान् इति चेत् युद्धं कृत्वा कुबेरं ततः प्रेषितवान्. कुबेरः ततः पलायनं कृत्वा अनन्तरम् अलकानगरं गत्वा तत्र स्थितवान् सः. अतः सः कुबेरं निर्जितवान्. निर्जितयक्षराजः. येन यक्षराजः पराजितः कृतः अस्ति सः निर्जितयक्षराजः. कथं निर्जितवान् इति चेत् सालाभिरामभुजनिर्जितयक्षराजः. रावणस्य भुजाः सन्ति. भुजौ न. अस्माकं सर्वेषां भुजौ. रावणस्य भुजाः कति भुजाः सन्ति? 20 भुजाः सन्ति. दृष्टवन्तः किल भवन्तः?
रावणस्य चित्रम्। अतः 20 भुजाः सन्ति। ते सर्वेपि कीदृशा इति चेत् सालाभिरामाः। अत्र सालशब्दस्य सर्जवृक्षः, सालवृक्षः। यः वृक्षः स्ट्रैट् उपरि गच्छति, मध्ये मध्ये शाखाः न भवन्ति, साक्षात् उन्नतः वृक्षः भवति, हिमालये भवति, तद्वत् रावणस्य भुजाः अत्यन्तं दीर्घाः, अभिरामाः, सुन्दराः। सालाभिरामाः, सर्जवृक्षवत् सुन्दराः। तादृशैः भुजैः, सालाभिरामभुजैः निर्जितः यक्षराजः येन सह। सालाभिरामभुजनिर्जितयक्षराजः येन स्वकीयैः सालवृक्षसदृशैः भुजैः कुबेरः वैश्रवणः पराजितः कृतः अस्ति, सः रावणः। सालाभिरामभुजनिर्जितयक्षराजः सः पुनः रजनीचराणां राजा अस्ति। रजनीचराः कीदृशाः इति चेत् हेलाभिभूतजगतः। ते सम्पूर्णं जगतेव अभिभवन्ति। अभिभवन्ति, आक्राम्यन्ति, आक्रमणं कुर्वन्ति राक्षसाः। कथम् इति चेत् अतीव कष्टेन न, हेलया। हेलया नाम लीलया, अतीव सुखेन। राक्षसाः जगति यत्र कुत्रापि आक्रमणं कर्तुम् इच्छन्ति चेत् अनुक्षणं गच्छन्ति, किमपि कुर्वन्ति, मारयन्ति एव। अतः हेलया ते जगत्त्रयमपि अभिभवन्ति। अतः हेलाभिभूत जगतः के इति चेत् रजनीचरः। तादृश रजनीचराणां राजा अस्ति। तादृशः रावणः चिरात् अवति। कामवती पुराणनगरी, येनां पुराणनगरी। कीदृशी नगरी इति चेत् नगरीति सानां पुराणनगरी राजा रावणः अवति। कीदृशः रावणः इति चेत् सालाभिराम भुजनिर्जितयक्षराजः। सः रावणः रजनीचराणां राजा। रजनीचराः कीदृशाः? हेलाभिभूतजगतः रजनीचराः। तेषां रजनीचराणां राजा चिरात् भवति। रजनीचराः राक्षसाः रात्रौ सञ्चारं कुर्वन्ति, ते रजनीचराः। तदेव उक्तवान्, भवती अपि प्रायशः रजनीचरी अस्ति, रात्रौ एव सञ्चरति किल। अतः रजनीचराणां राजा, रात्रिञ्चराणां राजा अस्ति, सः रावणः चिरात् भवति। भ्राता रावणः वा? तर्हि भवती शूर्पणखा भवति। रजनीचराणां राजा एनां लङ्कानगरी चिरात् भवति। अवति रक्षति। पुराणं पुरातनम् इत्यर्थः, पुराणनगरी। अत्र स्मर्तव्यः, सालशब्दस्य अर्थः प्राकारभित्तिः, काम्पौण्ड् वाल् इति अर्थः स्मरणीयः। एकः अर्थः सालशब्दस्य। पुनः सालशब्दस्य सर्जवृक्षः, सालवृक्षः। सालवत् अभिरामं सुन्दरं, सालवत् सालवृक्षवत् सुन्दरैः भुजैः येन यक्षराजः कुबेरः निर्जितः अस्ति। तादृशः रावणः। सः रावणः रजनीचराणां, कीदृशां रजनीचराणाम् इति चेत् हेलाभिभूतजगतां रजनीचराणां। यैः हेलया, अत्यन्तं लीलया जगत् सर्वमपि अभिभूयते, आक्रम्यते, तादृशानां राक्षसानां राजा चिरात् भवति। पठामः एकवारं। येनां पुराणनगरी नगरीति सालां, सालाभिरामभुजनिर्जितयक्षराजः, हेलाभिभूतजगतां रजनीचराणां, राजा चिरादवति रावणनामधेयः।
राजाचिरादवति रावणनामधेयः अग्रे किं सर्वं कुशलं किन्तु लङ्का नाम नगरी अस्ति तत्र रावणः इति राक्षसः अस्ति अग्रे किम् इति चेत् अम्भोजसम्भवमम् बहुभिस्तपोभिः आराधयन् वरमवाप परैर्दुरापम् तस्मादशेषभुवनं निजशासनस्य लक्षीकरोति रजनीचरचक्रवर्ती अम्भोजसम्भवम् बहुभिः तपोभिः आराधयन् वरम् अवाप परैः दुरापम् तस्मात् अशेषभुवनं निजशासनस्य लक्षीकरोति रजनीचरचक्रवर्ती। तत्सर्वं स्मरन्तु। एतानि वाक्यानि के वदन्तः सन्ति इति चेत् सर्वे देवाः विष्णोः पुरतः स्थित्वा वदन्तः सन्ति। एतस्य सर्वस्यापि अनर्थस्य कारणं किमिति चेत् कः इति चेत् एषः कः ब्रह्मा वदन्नस्ति इति वदन्नस्ति। सः रावणः अमुम् अम्भोजसम्भवम्। अम्भोजसम्भवः कः? ब्रह्मा। क्या अम्भोजभूः इति शब्दः आगतः अस्ति। अद्य अस्ति अम्भोजसम्भवः। एनम् अम्भोजसम्भवम् एतम् एनम् तदेव अर्थः। एनम् अम्भोजसम्भवम् अमुम् अदस्य शब्दः अस्ति। असौ अमु अमि अमुम् अदस्य शब्दः भवति। एतं ब्रह्माणं पुरतः एव अस्ति किल ब्रह्मा, अतः वदन्तः सन्ति अमुम् अम्भोजसम्भवम् बहुभिः तपोभिः आराधयन्। राक्षसः रावणः किं कृतवान् इति चेत् बहूनि तपांसि कृतवान्। ब्रह्मा सन्तुष्टः अभवत्। अतः बहुभिः तपोभिः एनं ब्रह्माणम् आराधयन् आराधनं कृत्वा सः वरं प्राप्तवान्। कीदृशं वरं प्राप्तवान् इति चेत् परैः दुरापम्। अन्यैः यत् प्राप्तुं न शक्यते तादृशं वरं। परैः दुरापम्। परैः अन्यैः दुरापं दुःखेन प्राप्तुं योग्यं न शक्यम् इत्यर्थः। प्राप्तुं न शक्यम् अन्यैः प्राप्तुम् अशक्यं तादृशं वरम् अवाप। कीदृशं वरं प्राप्तवान् आसीत् रावणः जानन्ति वा? किमिति वरं प्राप्तवान् आसीत्? सः चिन्तितवान् लोके समर्थाः के इति चेत् अन्ये सर्वेपि देवाः राक्षसाः एते सर्वेपि अत्यन्तं समर्थाः भवन्ति। मनुष्याः अत्यन्तम् असमीचीनाः इत्युक्ते दुर्बलाः। मनुष्यान् विहाय अन्ये केऽपि मां मारयितुं शक्ताः न भवेयुः इति वरं प्राप्तवान् आसीत्। वरं दत्तवान् ब्रह्मा। ब्रह्मा विष्णु अनयोः न ब्रह्मा शिवः अनयोः द्वयोरपि वरदानविषये बुद्धिः किञ्चित् न्यूना। सर्वाः कथाः पश्यन्तु। वरं यच्छतः अनन्तरं साहाय्यं करणीयं विष्णुना साहाय्यं करणीयं। तद्वदेव अम्भोजसम्भवम् अमुम् बहुभिः तपोभिः आराधयन् परैः दुरापं वरम् अवाप। अवाप प्राप्तवान्। दुरापं दुःखेन आप्तुं योग्यं दुर्लभम् इत्यर्थः। तादृशं वरं एषः अवाप प्राप्तवान्। तदनन्तरं तस्मात् अशेषभुवनं निजशासनस्य लक्षीकरोति। अतः रावणः वस्तुतः भूलोकस्य राजा, किन्तु सः इदानीं स्वस्य शासनस्य लक्ष्यरूपेण किं स्वीकरोति इति चेत् भूलोके केवलं न अशेषभुवनं स्वर्गलोकः पाताललोकः उपरिलोकः सर्वेपि सर्वमपि भुवनम् अशेषभुवनमपि स्वस्य शासनस्य
लक्ष्यीकृतवान् अस्ति, लक्ष्यं कृतवान् अस्ति। अतः इदानीं सर्वेषु लोकेषु रावणस्य एव आधिपत्यं चलति, ज्ञायते वा? अम्भोजसम्भवममुं बहुभिस्तपोभिः आराधयन् वरमवापपरेर्दुरापम् तस्मादशेषभुवनं निजशासनस्य लक्षीकरोति रजनीचरचक्रवर्ती। रजनीचरः राक्षसः, राक्षसानां चक्रवर्ती रजनीचरचक्रवर्ती सः। तेन वयं पराधीनाः इव भवामः। देवाः विष्णुं वदन्तः सन्ति, तेन रावणेन वयं सर्वेपि इदानीं पराधीनाः, स्वतन्त्राः न स्मः, पराधीनाः इव भवामः। स्वकीयं यथेच्छं कार्यं कर्तुं न शक्नुमः एव, पराधीनाः इव वयम् इदानीं भवामः इति आक्षेपं कृतवन्तः सन्ति। तत्र पुनः से रावणस्य कारणतः अस्माकं देवानां सर्वेषां कीदृशी दुर्गतिः आगता अस्ति इति वर्णयते। तत्र त्रयाणां वर्णनम् अत्र अस्ति। बहु सुन्दरं चम्पूरामायणस्य वर्णनम् एतदस्ति चतुर्णां। यद्यपि दीर्घं वाक्यं दृश्यते किन्तु भीताः मा भवन्तु, सरलमेव अस्ति। क्रमशः एकैकं शब्दं विवृत्य अहं कथयामि, पठामि। तथा हि तत्र प्रथमं कस्य विषये उच्यते इति चेत् वायुः। इन्द्रः, यमः, अग्निः, वायुः इत्यादि सर्वमस्ति किल, तेषां इदानीं प्रथमं वायोः विषये वदति। अहमेव पठामि, दीर्घमस्ति अतः। सोऽयं कदाचित् क्रीडाधराधरमारुह्य सावरोधवधूजनः चरणाभ्यां सञ्चरेत चेत् आगमिष्यत्यागः इति अनाविष्कृतातपः भयेन भगवान् सहस्रभानुरपि सङ्कुचितभानुरेव तत्सानूनि नूनं संश्रयते। प्रथमा स्थितिः अस्ति सूर्यस्य विषये, वायोः न क्षन्तव्यं, सूर्यस्य विषये वदन्नस्ति। रावणः किं करोति इति चेत् सर्वदा युद्धार्थं सः प्रवासार्थं गच्छति। यदा युद्धादिकं न भवति, गृहमागच्छति किल, तदा अवरोधवधूभिः सह, अवरोधशब्दस्य एकः अर्थः विघ्नः, अवरोधः इति एकः अर्थः अस्ति। पुनः अन्यः अवरोधः नाम अन्तःपुरम् इत्यर्थः। अवरोधवधूजनाः नाम अन्तःपुरस्य स्त्रियः। कदाचित् सः रावणः क्रीडाधराधरम् आरुह्य, धराधरः, भूधरः नाम पर्वतः, धराधरः पर्वतः। रावणस्य गृहस्य उद्यानं यदस्ति तस्मिन् उद्याने क्रीडाधराधरः अस्ति। क्रीडानिमित्तं निर्मितः पर्वतः, वास्तविकः पर्वतः नास्ति। तत्र पर्वतं कल्पितवन्तः सन्ति, कृतकः पर्वतः, स क्रीडार्थमस्ति। अतः क्रीडाधराधरः, क्रीडाशैलं, क्रीडापर्वतः। कदाचित् रावणः क्रीडाधराधरम् आरुह्य, क्रीडानिमित्तं निर्मितं पर्वतम् आरुह्य सावरोधवधूजनः, अवरोधवधूजनैः सह, अन्तःपुरस्त्रीभिः सह क्रीडापर्वतस्य आरोहणं करोति। सावरोधवधूजन, अवरोधवधूजनसहितः क्रीडापर्वतस्य आरोहणं कृत्वा चरणाभ्यां सञ्चरेत चेत्, सर्वदा वेहिकल् मध्ये एव गच्छति, कदाचित् पादाभ्यां चलति। रावणः यत्र कुत्रापि गच्छति चेत् कथं गच्छति? पुष्पकविमाने खलु। इदानीं कदाचित् सः अन्तःपुरस्त्रीभिः सह वाकिङ्ग् गच्छति,
कुत्र इति चेत् क्रीडाधराधरं गच्छति। तत्र सञ्चरेत चेत्, यदा सञ्चरति तदा सञ्चरति चेत् आगमिष्यति आगः इति। तदा यदि सूर्यः प्रज्वलन् भवति चेत् अपराधः भवति। आगमिष्यति आगः, आगः नाम अपराधः। आगमिष्यति आगः इति अपराधः भविष्यति इति। एषः सूर्यः किं करोति इति चेत् अनाविष्कृत आतपः। सूर्यः अस्ति चेत् आतपः आगच्छति एव, किन्तु एषः सूर्यः यदि प्रखरतया सूर्यः ज्वलति रावणस्य कोपः भवति। अतः सः आतपस्य आविष्कारं न करोति। अनाविष्कृत आतपः, स्वल्पकिरणानेव ददाति सः। अनाविष्कृत आतपः एषः भगवान्। सर्वेपि सन्ति तत्र। एषः ब्रह्मा एवं कृतवान्, एषः सूर्यः इदानीम्, एषः भगवान्। वस्तुतः सः सहस्रभानुः इति प्रसिद्धः। सहस्रकिरणः, सूर्यस्य सहस्रं किरणः, किन्तु सहस्रभानुरपि सङ्कुचितभानुः एव। सहस्रकिरणाः भवन्ति चेत् रावणस्य कोपः भवति। किरणानां सङ्कोचं कृत्वा सः इदानीं सङ्कुचितभानुः। सहस्रभानुरपि सङ्कुचितभानुः एव तत् सानूनि संशयते। पर्वतस्य अधस्तनभागः सानुप्रदेशः इति कथ्यते। सानुप्रदेशः, पर्वतस्य सानूनि कः आश्रयते? सूर्यः संश्रयते, आश्रयते, तत्र तिष्ठति। कदा रावणः कदाचित् अन्तःपुरस्त्रीभिः सह क्रीडाधराधरमारुह्य ततः अधः आगच्छन् भवति चेत्, तदा महान् सूर्यप्रकाशः भवति चेत् रावणस्य कोपः भवति इति कृत्वा सूर्यः स्वल्पमेव आतपं प्रसारयन् सः कष्टेन तत्र तिष्ठति। अनाविष्कृत आतपः सः भयेन। भगवान् सहस्रभानुरपि सङ्कुचितभानुः एव तत् सानूनि, पर्वतस्य सानूनि। सानुप्रदेशः इत्यस्य किं वक्तव्यं प्रथमभाषायां? कन्नडभाषायां कोऽपि कापि जानाति? तप्पलुप्रदेशः इति वदन्ति पर्वतस्य। पर्वतः एवमस्ति चेत् एषः प्रदेशः तस्य सानुप्रदेशः। स्लोप्स्, तत्र मेघाः तिष्ठन्ति, सा प्रदेशः तत्र तत् सानूनि एषः संश्रयते। एषा सूर्यस्य दुरवस्था भवति। ज्ञातं वा? सूर्यः इदानीं सहस्रभानुः इति तस्य नाम। इदानीं सः सहस्रभानुः न, सङ्कुचितभानुः। अत्र भानुशब्दस्य किरणः इत्यर्थः। सहस्रकिरणोऽपि सः सङ्कुचितकिरणः भूत्वा कथमपि तत्र आश्रित्य तिष्ठति। पुनः चन्द्रस्य कथा अस्ति। चन्द्रस्य विषये एकं दीर्घं वाक्यमस्ति। यद् चम्पूरामायणे प्रसिद्धम् इदं वाक्यं। दर्शनेनैव भयं भवेत् किल? भयं नास्ति। अस्माकं प्रदेशे केचन स्वकीयं पाण्डित्यं दर्शयितुं कण्ठस्थीकृतं किञ्चित् श्रावयन्ति। तत्र किञ्चित् दीर्घं वाक्यं श्रावणीयम् इत्युक्ते एतद् वाक्यं श्रावयन्ति। कथमस्ति इति चेत् वाक्यमेवमस्ति। एष मृगाङ्कोऽपि मृगयायास परिश्रान्तिविश्रान्त्यै ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्यविचित्रतरशातकुम्भस्तम्भाग्रप्रत्यग्रप्रत्युक्तस्फटिकशिलाशालभञ्जिकापुञ्ज करतलकलितनिजोपलमय कलशमुखाच्छाच्छाम् अविच्छिन्नधारामम्बुधारां निजकराभिमर्शात् आपादयन् तस्य प्रसादपिशूनानां शुनासीरचिरकाङ्क्षितानां विंशतिविधवीक्षणानां क्षणमात्रं पात्रं भवति। एषः सूर्यः एवम् इत्युक्तमस्ति। एषः मृगाङ्कः। मृगाङ्कः नाम कः? चन्द्रः। चन्द्रस्य स्थितिः का अस्ति इति चेत् प्रथमम् एतद् विस्मरन्तु। अहं वदामि प्रथमम्, अत्र न पश्यन्तु।
कथं वर्णितमस्ति इति चेत् रावणस्य बात्रूम् स्नानगृहं कीदृशमस्ति अतिविशिष्टं रावणस्य स्नानगृहमस्ति रावणः कदाचित् सेवकैः सह मृगयां कर्तुं गच्छति मृगया आखेटं कर्तुं गच्छति मृगयायाम् आयासं यदा सः प्राप्नोति तदा गृहमागच्छति गृहमागत्य प्रथमं कार्यं किं करोति स्नानं करोति श्रान्ताः भवन्ति चेत् सायमपि पुनः स्नानं कुर्वन्ति किल अतः इदानीं मृगयायासपरिहारार्थं सः आगत्य स्नानगृहं प्रविशति स्नानगृहप्रवेशसमये रावणः महाराजा अस्ति सेवकाः सर्वेपि नमस्कारं कुर्वन्तः एव आगच्छन्ति पृष्ठतः कोऽपि MLA अस्ति चेत् सः गच्छन् भवति चेत् यावत् दृश्यते नमस्कारं कुर्वन्तः भवन्ति तथैव नमज्जनाः नमस्कारं कुर्वन्तः जनाः तस्य तु पृष्ठतः एव आगच्छन्ति तथा रावणः नमस्कारं स्वीकुर्वन् बात्रूं प्रविशति कीदृशमस्ति रावणस्य स्नानगृहमिति चेत् तत्र अनेके सुवर्णस्तम्भाः सन्ति कीदृशाः स्तम्भाः सुवर्णस्तम्भाः स्तम्भानाम् उपरि शालभञ्जिकाः सन्ति शालभञ्जिका विग्रहाः इदानीं बेलूरु हळेबीडु इत्यादिषु तत्र सुन्दरीणां विग्रहाः निर्मिताः दृश्यन्ते शालभञ्जिका इति कथ्यते विग्रहः सुवर्णस्तम्भेषु शालभञ्जिकाः सन्ति शालभञ्जिकाः किं गृहीतवत्यः इति चेत् हस्तेन कुम्भं गृहीतवत्यः तत् शालभञ्जिका तथैव कुम्भः अस्ति किल सः कुम्भः केन निर्मितः इति चेत् चन्द्रकान्तमणिना निर्मितः चन्द्रकान्तमणिः इति एकः मणिः भवति तस्य वैशिष्ट्यं नाम चन्द्रकान्तशिलायां निर्मितं किमपि अस्ति चेत् चन्द्रस्य किरणानां दर्शनं भवति चेत् ततः जलं स्रवति कीदृशं जलं चन्द्रकान्तशिलातः स्रवति शीतलं जलं स्रवति अतः इदं रावणः यदा श्रान्तः भूत्वा स्नानगृहं प्रविशति तदा एताः शालभञ्जिकाः यं कुम्भं गृहीतवत्यः अनेकाः कुम्भं गृहीतवत्यः कुम्भतः शीतजलं बहिरागच्छति कथं बहिरागच्छति इति चेत् चन्द्रकिरणाः पतन्ति इति कारणतः रावणः सन्तोषेण स्नानं कर्तुं गतवान् शीतलं जलं लब्धम् अरे कः शीतजलं व्यवस्थापितवान् इति आकाशं पश्यति चन्द्रः अस्ति ओ एषः व्यवस्थां कृतवान् इति सन्तोषेण एकवारं चन्द्रं पश्यति कतिभिः नेत्रैः 20 नेत्रैः पश्यति सः 20 नेत्रैः एकवारं दृष्टिं पातयति तदा चन्द्रः अहं कृतार्थः इति चिन्तयति 20 विधवीक्षणानां सह क्षणमात्रं पात्रं भवति एकवारं पश्यति तावदेव तदा चन्द्रः कृतार्थः इति चिन्तयति एतद् वर्णनमस्ति एतस्मिन् वाक्ये अनि क्रमशः गच्छामः पश्यन्तु एषः मृगाङ्कः अपि मृगाङ्कः चन्द्रः चन्द्रे एकं चिह्नमस्ति अथवा शशाङ्कः शशः इव अस्ति इति केचन वदन्ति अतः शशाङ्कः इति न शशङ्कः न मृगः इव अस्ति इति वदन्ति अतः मृगाङ्कः इति तस्य नाम एषः मृगाङ्कः अपि मृगयायासपरिश्रान्तिविश्रान्त्यै मृगयायाः आयासः मृगयायासस्य परिश्रान्तिः अस्ति ततः विश्रान्तिं स्वीकर्तुं मृगयायासपरिश्रान्ति विश्रान्त्यै तन्निमित्तं चतुर्थी विभक्ति विश्रान्त्यै ससम्भ्रमं स्नानगृहं गच्छति सः कथं गच्छति सम्भ्रमवशात् त्वरया ससम्भ्रमं नमज्जनपरिवृते मज्जनगृहाभिमुखे स मज्जनगृहं गच्छति स्नानम् इत्यर्थे मज्जनम् इति शब्दः अस्ति मज्जनगृहं स्नानगृहं स्नानगृहाभिमुखः भवति मज्जनगृहाभिमुखः भवति तदा एते जनाः के जनाः इति चेत् नमज्जनाः नमन्तः जनाः नमज्जनाः तादृशाः नमज्जनाः रावणं परिवृताः भवन्ति
अतः सः नमज्जनपरिवृतः मज्जनगृहाभिमुखः। पश्यन्तु, मज्जनगृह समानशब्दः अस्ति। अतः नमज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे। मज्जनगृह अभिमुखं कः गच्छति इति चेत् रावणः इति न उक्तम्, अभिमुखे दशमुखे समानशब्दः, अभिमुखे दशमुखे। नमज्जन परिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्य तत्र भवं तत्रत्यम् अत्र भवं अत्रत्यं कुत्र भवं कुत्रत्यं कुत्र जातः इत्यर्थः। अहं मिलामि चेत् मां पृच्छन्ति भवान् कुत्रत्यः इति पृच्छन्ति, नाम कुत्र जातः इत्यर्थः। भवती कुत्रत्या, भवान् कुत्रत्यः, किमे तत्रत्यः अत्रत्यः कुत्रत्यः इति शब्दः अस्ति। अतः तत्रत्यं नाम तत्र विद्यमानं, तत्र भवं तत्रत्य विचित्रतर शातकुम्भस्तम्भाः। तत्र विचित्र अनेकविधाः विचित्राः स्तम्भाः सन्ति। कीदृशाः स्तम्भाः इति चेत् शातकुम्भस्तम्भाः। शातकुम्भशब्दस्य सुवर्णः इत्यर्थः। अप्रसिद्धः शब्दः किल। तत्रत्य विचित्रतर शातकुम्भस्तम्भाः। चित्रविचित्राः स्तम्भाः सन्ति, एकैकस्य आकारः भिन्नः अस्ति। अतः तत्रत्य विचित्रतर शातकुम्भस्तम्भाः सन्ति। तासाम् अथवा तेषां स्तम्भानाम् अग्रभागे उपरि इत्यर्थः। स्तम्भाग्रे शातकुम्भस्तम्भाग्र। तत्र प्रत्युक्ताः सन्ति। प्रत्युक्ताः नाम कीलिताः। कीलिताः, कीलितं कीलनं कृतमस्ति। एतत् किञ्चिदस्ति, एतदत्रैव यथा तिष्ठे अहं काञ्चित् व्यवस्थां करोमि, अहं कीलयामि, कीलिता अस्ति। अतः इदानीं शातकुम्भस्तम्भाग्रेषु तत्र शातकुम्भस्तम्भाग्रेषु प्रत्युक्ताः सन्ति। कदा प्रत्युक्ताः शिलास्थालपञ्जिकाः इति चेत् प्रत्यग्रतया। प्रत्यग्रं नाम किमिति चेत् फ्रेश् इत्यर्थः। प्रत्यग्रं वयं सम्भाषणशिबिरादिषु सम्भाषणं कुर्मः, शाकविक्रयिकस्य सम्भाषणं स्वीकुर्वन्तु शाकानि सन्ति, प्रत्यग्राणि सन्ति, पुष्पाणि प्रत्यग्राणि सन्ति, फ्रेश् इत्यर्थः। अतः प्रत्यग्रतया प्रत्युक्तानि इदमिदानि ह्यः परह्यः न, प्रत्यग्रतया प्रत्युक्तानि यानि सन्ति स्फटिकशिलाशालभञ्जिकाः सन्ति। तेषु स्तम्भेषु स्फटिकशिला नाम तदेव चन्द्रकान्तशिला, शिलायाः शालभञ्जिकाः सन्ति, विग्रहाः सन्ति। स्फटिकशिलाशालभञ्जिकाः सन्ति। एकानां शालभञ्जिकानां पुञ्जः, पुञ्जः नाम समूहः, समूहः। अतः स्फटिकशिलाशालभञ्जिका पुञ्जः अस्ति। तस्य करतले करकलिता, करेण कलितं नाम गृहीतं, करकलिता करेण गृहीतं। पुनः अर्थं गृह्णन्तु। सुवर्णमयाः स्तम्भाः, तेषु स्तम्भेषु प्रत्यग्रतया प्रत्युक्ताः सन्ति काः इति चेत् शालभञ्जिकाः। शालभञ्जिकानां करेषु गृहीताः सन्ति, करकलिताः के सन्ति इति चेत् निजोपलमया। चन्द्रमुद्दिश्य वदन्नस्ति स्वकीय उपलं, चन्द्रोपलं नाम चन्द्रकान्तशिला, निजोपलं चन्द्रकान्तशिला। तस्य मुखात् अच्छा इति एकः शब्दः अस्ति। हिन्दीजनाः अस्माकमेव अच्छा इति वदन्ति, वयं वदामः अस्माकमपि अच्छा इति। अच्छा शब्दः संस्कृतशब्दः। अच्छं नाम स्वच्छम् इत्यर्थः। अच्छाच्छाम् अम्बुधारा, अतीव स्वच्छाम् अम्बुधारा, अच्छाच्छाम् अविच्छिन्नधाराम् अम्बुधारा। यदि चन्द्रः चन्द्रकान्तशिला निर्मितानां कलशानाम् उपरि किरणं पातयति,
अतः निरन्तरं ततः जलम् आगच्छति। अविच्छिन्ना अम्बुधारा अस्ति। स्नानसमये अम्बुधारा आगच्छति इति चिन्तयतु। भवताम् अत्र समस्या नास्ति। अस्माकं देशे तथैव भवति, बहुवारं भवति। स्नानं कुर्वन्तः भवामः, मध्ये जलं समाप्तं। विच्छिन्ना धारा भवति, स्नानं समाप्तं न भवति, छिन्नधारा भवति चेत्। अत्र तथा नास्ति। अविच्छिन्नधारा अम्बुधारा आपादयति, निर्माति चन्द्रः। कथमिति चेत् निजकराभिमर्श। निज नाम स्वकीयम् इत्यर्थः। स्वकीयकिरणानां स्पर्शात्, अभिमर्शः स्पर्शात्, निजकराभिमर्शात्, स्वकीयकिरणानां स्पर्शात् सः अविच्छिन्नाम् अम्बुधाराम् आपादयन् अस्ति। जलधारा अविच्छिन्ना यथा भवेत् तथा कुर्वन् सः, आपादयन् कुर्वन्, एवं व्यवस्थां कुर्वन् सः रावणस्य वीक्षणानां पात्रं भवति। रावणस्य वीक्षणानां नाम दृष्टीनां, नेत्राणां। कति नेत्राणाम् इति चेत् 20विधवीक्षणानां। रावणस्य 10 मुखानि, प्रतिमुखं नेत्रद्वयम्, आहत्य 20 विधवीक्षणानि तेषां। तद् सा दृष्टिः कीदृशी इति चेत् प्रसादपिशुना दृष्टिः। पिशुनं नाम सूचकम् इत्यर्थः। प्रसादसूचिका दृष्टिः इत्युक्ते रावणस्य स्नानस्य व्यवस्थां कृतवान् किल एषः, अतः रावणः किञ्चित् अनुग्रहं कृतवान् इव, प्रीत्या पश्यति। अनुग्रहसूचकानां, प्रसादपिशूनानाम् अनुग्रहसूचकानां तादृशदृष्टिः अस्ति किल, सा दृष्टिः शुनाशीरचिरकाङ्क्षिता। शुनाशीर नाम शब्दस्य अर्थः पुनः देवेन्द्रः। देवेन्द्रः इत्यर्थे कति शब्दाः आगताः इति अनन्तरं गणयन्तु भवन्तः। तर्हि एषः कः देवेन्द्रः इति चेत् शुनाशीर। सा शुनाशीरः चिरं काङ्क्षते। रावणः एकवारं मम उपरि अनुग्रहदृष्टिं करोतु इति दीर्घकालं सा प्रतीक्षते, किन्तु तेन न प्राप्यते। शुनाशीरचिरकाङ्क्षितानां 20विधवीक्षणानां पात्रं भवति। कः? चन्द्रः। कियत्कालपर्यन्तम् इति चेत् क्षणमात्रं पात्रं भवति। अतः रावणस्य स्नानार्थम् उत्तमशीतजलायाः व्यवस्थां कृत्वा चन्द्रः अहं धन्यः इति चिन्तयति। अतः इदानीम् अस्माकम् एतस्य चन्द्रस्य किं कार्यम् इति चेत् रावणस्य स्नाननिमित्तं जलस्य व्यवस्थापनं, शीतजलस्य व्यवस्थापनं कृत्वा चन्द्रः अहं धन्यः इति चिन्तयति। एकवारं वदामि, एष मृगाङ्कोऽपि मृगयायास परिश्रान्तिविश्रान्त्यै ससम्भ्रमं नमज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे। कोऽपि शब्दः न ज्ञातः चेत् वदन्तु। तत्रत्य विचित्रतर शातकुम्भ स्तम्भाग्र सुवर्णस्तम्भानाम् अग्रभागे प्रत्यग्रतया प्रत्युक्तानि इदमिदानीं कीलितानि। प्रत्यग्र प्रत्युक्त स्फटिकशिलाशालभञ्जिका, स्फटिकतया निर्मिताः शालभञ्जिका। तासां करतलकलितानि हस्ते गृहीतानि निजोपलमयानि। उपलं नाम शिला इत्यर्थः। का शिला? निजोपल। चन्द्रस्य निजशिला नाम चन्द्रकान्तशिला। चन्द्रकान्तशिला कलश, कलशाः चन्द्रकान्तशिलया निर्मितानि। तादृशकलशमुखात् अच्छाच्छा अतीव स्वच्छा अविच्छिन्नाम्बुधारा, अविच्छिन्ना अम्बुधारा जलधारा आपादयन् कुर्वन्। कथं कुर्वन् इति चेत् निजकराभिमर्शात् आपादयन् तस्य प्रसादपिशूनानाम् अनुग्रहसूचकानां। रावणः अनुग्रहं करोति इत्युक्ते किमपि ददाति इति न, एकवारं प्रीत्या पश्यति चेत् अनुग्रहः। अतः अनुग्रहसूचकानां प्रसादपिशूनानां शुनाशीरचिरकाङ्क्षितानां
देवेन्द्रेण दीर्घकालात् यदर्थं प्रतीक्षा क्रियते तादृशानां सुनासीरचिरकाङ्क्षितानां 20विधवीक्षणानां 20विधदृष्टीनां क्षणमात्रं पात्रं भवति। सूर्यस्य अवस्था तादृशी अस्ति, चन्द्रस्य अवस्था एतादृशी अस्ति। सर्वे शब्दाः ज्ञाताः वा? अच्छा अच्छा, तद् किं शीघ्रं शीघ्रं गच्छामि द्वारम् उच्यते किल, तद्वत् अच्छा अच्छा अत्यन्तं स्वच्छम् इत्यर्थः। अच्छा अच्छा, स्वच्छम् अच्छं द्वयमपि समानं। सु अच्छं स्वच्छं, स्वच्छं स एव शब्दः। अच्छा अच्छा, ससम्भ्रमं सम्भ्रमम् इति कस्मिन् अर्थे वदति इति चेत् सन्तोषेण इति न, अर्थद्वयमस्ति। कदाचित् सम्भ्रम, गृहे महान् सम्भ्रमः इति उच्यते, सन्तोष इत्यर्थेपि प्रयोगः अस्ति। अन्यः सम्भ्रमः नाम गडबड इति वदन्ति, हौ सम्भ्रमः किं करणीयम् इति न ज्ञायते। रावणः इदानीं यदा स्नानगृहं गच्छन् अस्ति, नमस्कुर्वन्तः पृष्ठतः गच्छन्ति, कदा किं वदति वक्तुं न शक्यते। ससम्भ्रमं नाम जनैः परिवृतः सः त्वरया इत्यर्थः स्नानगृहं गच्छन् अस्ति। प्रसादपिशुनानाम् अनुग्रहसूचकानां, पिशुनं नाम अत्र पिशुनशब्दस्य सूचकः इत्यर्थः। पिशुनशब्दः अन्यस्मिन् अर्थे अस्ति, यः सर्वदा अन्यस्य विषये दुष्टं वचनं वदति। गीता भगिनी अस्ति किल, किञ्चित् डेञ्जरस् इति वदति, कदाचित् वदति, तादृशवचनं कथनमस्ति किल, तस्य किं पिशुनं पैशुनम् इति वदन्ति, करणे वदन्ति अहितं वचनं, तादृशं वचनं यः वदति सः पिशुनः इति कथ्यते, एकः अर्थः। अन्यः अर्थः सूचकः इत्यर्थः। अत्र प्रसादपिशुनानां नाम अनुग्रहसूचकानां। न तस्य पिशाचेः तस्य सम्बन्धः नास्ति, न न न नास्ति नास्ति। पिशुनशब्दस्यैव अर्थद्वयम्, एकः पिशुनो दुर्जनः कलः, दुर्जनः इत्यर्थेपि पिशुनशब्दः अस्ति, अन्यः सूचकः इत्यर्थेपि अस्ति। अमरकोशे एकविधः अर्थः दर्शितः भवति, तादृशाः अन्येपि कोशाः सन्ति। मेदिनीकोशः इत्यस्ति, हलायुधकोशः इति भवति, बहवः कोशाः भवन्ति। अन्यस्मिन् कोशे पिशुनशब्दस्य सूचकः इति अर्थः दर्शयति। का न सूचयति तावदेव। इदानीं न असम्यक् केवलं न, शुभमपि भवितुमर्हति। शुभपिशुनं शुभसूचकम् इत्यपि भवति, एतदेकं शुभपिशुनं शुभसूचकम् इत्यपि वक्तुं शक्यते, असम्यक् एव इति नास्ति। एतां पङ्क्तिं यदा कदापि, इदानीमेव न, द्वित्रवारं स्वयमेव पठित्वा शक्यं चेत् कण्ठस्थं कुर्वन्तु, बहु समीचीनमस्ति। एकवारं पठामि तावदेव। एष मृगान् कोऽपि मृगयायासपरिश्रान्तिविश्रान्त्यै ससम्भ्रमं न मज्जनपरिवृते मज्जनगृहाभिमुखे दशमुखे तत्रत्यविचित्रतरशातकुम्भस्तम्भाग्रप्रत्यग्रप्रत्युक्तस्फटिकशिलाशालभञ्जिकापुञ्ज करतलकलितनिजोपलमयकलशमुखाच्छाच्छाम् अविच्छिन्नधारामम्बुधारां निजकराभिमर्शादापादयन् तस्य प्रसादपिशुनानां शुनासीरचिरकाङ्क्षितानां 20विधवीक्षणानां क्षणमात्रं पात्रं भवति। कण्ठस्थीकर्तुं शक्यते वा? प्रयत्नं कुर्वन्तु कदाचित्, नो चेत् बालानां मुखात् कण्ठपाठं कारयतु, समीचीनम्। अनन्तरं तेन पुलस्त्यनन्दनेन सङ्क्रन्दनवनात् स्वमन्दिरोद्यानमानीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वाच्च करारविन्दकलित कनककलशाच्च मन्दोष्णं स्यन्दमानैः अम्बुभिः जम्बालितालवालस्य पचेलिमानामपि कुसुमानां पतनभयमाशङ्कमानाः पवमानाः परिस्पन्दितुमपि प्रभवो न भवन्ति। इदानीं वायूनां स्थितिः का अस्ति? वायूनाम् इति बहुवचनं किमर्थम् इति चेत्
पञ्चप्राणाः पञ्चवायवः इति प्रसिद्धाः। तस्मात् कारणात् एते वायवः। इदानीं सूर्यस्य सा स्थितिः, चन्द्रस्य एषा स्थितिः, वायूनां का स्थितिः इति चेत् वायवः लङ्कायां वेगेन परिस्पन्दितुमपि न शक्नुवन्ति। किमर्थम् इति चेत् रावणस्य गृहे उद्यानमस्ति, गार्डनिङ्ग् करोति स्म रावणः बहु। तदर्थं सः किं करोति इति चेत् भिन्नभिन्नस्थानेभ्यः नूतनानि सस्यानि आनीय आरोपयति स्म। कुतः इति चेत् देवलोकं सः कदाचित् गच्छति, देवलोकं गत्वा मन्दारमाल्यम् इत्यादि पूर्वमागतमासीत् किल, मन्दारादिसस्यानि आनीय अत्र आरोपयति। गार्डन् प्रति सस्यमानीय स्थापितं चेत् पर्याप्तं वा? प्रतिदिनं किं करणीयं? तदर्थं जलसेचनं करणीयं। जलसेचनं केन करणीयं? तदर्थं रावणः देवलोकं यदा गच्छति आगमनसमये सुरसुन्दरीः गृहीत्वा आगच्छति। तत्र सस्यानां जलदानकार्यं कासाम् इति चेत् सुरसुन्दरीण, याः बन्दीकृत्य आनयति ताः सुरसुन्दर्यः रावणस्य उद्याने सस्यानां जलसेचनं कुर्वन्ति। देवस्त्रीणां सा स्थितिः अस्ति। यदा ताः तेषां सस्यानां जलसेचनं कुर्वन्ति शीतलं जलं तत्र पतति। यदा शीतलं जलं यदा तत्र पतति तस्मिन्नेव समये तासां देवलोकस्य स्मरणं भवति, दुःखं भवति, नेत्राभ्याम् उष्णं जलमपि पतति। सो शीतं जलं पतति, उष्णं जलमपि पतति। सो शीतजलम् उष्णजलं द्वयमपि मिलित्वा सस्यानि शीघ्रं वर्धन्ते, शीघ्रं प्रवृद्धानि भवन्ति, तत्र पुष्पाणि भवन्ति। पुष्पाणि इदानीं पतितुं सन्नद्धानि सन्ति, पतनोन्मुखानि सन्ति। रावणः यदा उद्यानम् आगच्छति सर्वाणि पुष्पाणि विकसितानि भवेयुः, यथा अस्माकम् अत्र गार्डन् मध्ये अस्ति तथा सर्वाणि पुष्पाणि विकसितानि सन्ति। तदा वायुः यदि वेगेन वाति पुष्पाणि पतन्ति, पुष्पाणि पतन्ति चेत् रावणस्य कोपः भवति। तस्मात् कारणात् वायवः अपि सम्यक् स्पन्दितुं न शक्नुवन्ति। पुष्पाणि पतन्ति चेत् रावणस्य कोपः भवति इति कृत्वा सम्यक् परिस्पन्दितुमपि वायवः न शक्नुवन्ति। एषः अभिप्रायः अस्मिन् भागे अस्ति। कथमस्ति इति पश्यामः। तेन पुलस्त्यनन्दनेन, पुलस्त्यनन्दनः नाम रावणः, पुलस्त्यमहर्षिः, तस्य पुत्रः विश्रवाः इति, तस्य पुत्रः रावणः, अतः सः पुलस्त्यनन्दनः, विश्रवसः पुत्रः। अतः पुलस्त्यनन्दनः तेन संक्रन्दननन्दनात्, संक्रन्दनः देवेन्द्रः, संक्रन्दनः सुरवन्दितेन संक्रन्दनेन विहितासनसंविभागः, तत्र आगतमासीत् किल। अतः इदानीं संक्रन्दनस्य नन्दना, इन्द्रस्य उद्यानस्य नाम नन्दनम् इति। संक्रन्दननन्दनात् स्वमन्दिरोद्यानं प्रति, स्वस्य मन्दिरस्य उद्यानं प्रति आनीतस्य मन्दारप्रमुखस्य, मन्दारवृक्षः इति एकः वृक्षः, मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य, पुनः वृन्दारकः नाम देवः, तरुः नाम वृक्षः, देववृक्षसमूहस्य वृन्दारकतरुवृन्दस्य, देवलोकस्य वृक्षाणां समूहस्य, वृन्दारकतरुवृन्दस्य देववृक्षाणां समूहस्य बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वा, बन्दीकृताः सुरसुन्दर्यः, देवलोकस्य सुन्दर्यः याः सन्ति ताः सः बन्दीकृत्य आनयति, बन्धिनीः कृत्वा आनयति। अतः ताः सर्वाः बन्दीकृताः भवन्ति। बन्दीकृताः
याः सुरसुन्दर्यः सन्ति तासां नयन इन्दीवर इन्दीवरं कमलं नयनकमलात् नयनकमलद्वन्द्वात् नयनेन्दीवरद्वन्द्वात् च करारविन्दकलित कनककलशाच्च सो नेत्रकमलाभ्यां जलं पतति पुनः जलं स्थापयितुं कुम्भः कीदृशः इति चेत् कनककलशः सुवर्णवर्णस्य कलशः चिन्तयन्तु गार्डन् मध्ये जलदानार्थं सुवर्णस्य कुम्भः रावणस्य अतः कनककलशात् तद् करारविन्दकलितं करारविन्दं करकमलं करकमलेन कलितं नाम गृहीतं बन्दीकृत सुरसुन्दरी नयनेन्दीवरद्वन्द्वाच्च करारविन्दकलित कनककलशाच्च मन्दोष्णं स्यन्दमानैः जलं पतति कीदृशं भवति तद् चेत् मन्दोष्णम् उक्तवान् किल किञ्चित् शीतलं तद् एतद् उष्णं मिलित्वा मन्दोष्णं भवति मन्दोष्णं स्यन्दमानैः अम्बुभिः जम्बालित आलवालस्य सो वृक्षान् आरोपयन्ति वृक्षस्य पार्श्वे किञ्चित् जलस्थापनार्थं किञ्चित् गर्तः इव क्रियते किल तस्य नाम आलवालः इति एकः शब्दः अस्ति आलवाल भवतां भाषायां कः शब्दः अस्ति अहं न जानामि वृक्षस्य पार्श्वे जलं स्थातुं स्वल्प मृत्तिकां पार्श्वे कृत्वा गर्तः इव क्रियते किल आलवालशब्दः उच्यते तद् आलवालं सर्वमपि एतैः जलैः जम्बालितमस्ति जम्बालितं नाम पङ्किलं जातमस्ति पङ्कसहितं जातमस्ति पङ्कसहितं जम्बालितम् अस्ति आलवालं जम्बालितमस्ति कैः इति चेत् जलैः कीदृशैः जलैः इति चेत् नेत्र कमलात् स्यन्दमानैः तथैव कनककलशाच्च स्यन्दमानैः जलैः आलवालं सर्वं जम्बालितमस्ति तादृशस्य जम्बालित आलवालस्य कुसुमाना कीदृशकुसुमानाम् इति चेत् पचेलिमानां कुसुमाना भगिनी पचेलिमा इति एकः विशिष्टः शब्दः पचेलिमं नाम पतनोन्मुखं पतननिमित्तं सज्जमस्ति किञ्चित् कम्पयति चेत् पतति तादृशं पुष्पमिदस्ति पचेलिमम् इति कथ्यते आम्रवृक्षः भवति फलं भवति पक्वं भवति अतीव पक्वं भवति किञ्चित् कम्पयति चेत् पतति तद् पचेलिमं पतनोन्मुखं तत्र पचेलिमानां नाम पतनोन्मुखानां कुसुमानां पतनभयम् आशङ्कमानः एषः वायुः वेगेन गच्छामि चेत् पतति अतः पतनस्य भयम् आशङ्कमानः तस्य विषये शङ्कां कुर्वन् सः पवमानः अत्र बहुवचनं वायवः एते वायवः परिस्पन्दितुमपि प्रभवः न भवन्ति कम्पितुमपि समर्थाः न भवन्ति रावणस्य उद्याने वायवः अपि सम्यक् न वान्ति तर्हि तस्य एसी व्यवस्था कथमिति प्रश्नः भवेत् अन्तः सर्वत्र सम्यगेव वायुः वाति केवलम् उद्याने पुष्पाणि न पतेयुः इति कारणतः तदा तथा तिष्ठन्ति इत्यर्थः पठामः एकवारं तेन पुलस्त्यनन्दनेन सङ्क्रन्दननन्दनात् स्वमन्दिर उद्यानमानीतस्य मन्दारप्रमुखस्य वृन्दारकतरुवृन्दस्य बन्दीकृतसुरसुन्दरी नयनेन्दीवरद्वन्द्वाच्च करारविन्दकलितकनककलशाच्च मन्दोष्णं स्यन्दमानैः अम्बुभिः जम्बालितालवालस्य पचेलिमानामपि कुसुमानां पतनभयमाशङ्कमानाः पवमानाः परिस्पन्दितुमपि प्रभवो न भवन्ति समर्थाः न भवन्ति कोऽपि अज्ञातः शब्दः पृच्छति स्यन्दमानाः स्रवन्तः जलधाराः स्रवन्ती जलधारा स्यन्दमाना जलधारा स्यन्दमानैः अम्बुधाराभिः नन्दनं देवेन्द्रस्य उद्यानं नाम नन्दनं नन्दनवनं
तत्र नन्दनः नाम पुत्रः इत्यर्थः। न पुलस्त्य शब्दस्य पुलस्त्य इत्यपि पुत्रस्यापि पुलस्त्य। यथा रघूणाम् इत्यस्ति, रघुः अपि रघुः, रघोः पुत्रः अपि रघुः, श्रीरामः अपि रघुः। अतः पुलस्त्य शब्दस्य सोऽपि एषः पुत्रोऽपि पुलस्त्य न भवत्वा। अन्य शब्दः वाक्यद्वयं समापयामः पुनः। एतेपि पावकाः रूढिशङ्कावः हुतवहाख्यां वहन्तः तद्गृहे गार्हपत्यपुरोगाः पौरोगवधुरं दधते। पुनः एकस्य विषयं वर्णयते। एते सन्ति के इति चेत् पावकाः। पावकः नाम कः? अग्निः, अग्नयः। बहुवचनप्रयोगं कृतवान् अस्ति अत्रापि पावकाः। किमर्थमिति चेत् त्रिविधाः अग्नयः सन्ति। गार्हपत्यः अत्र नास्ति, आवश्यकं चेत् लिखन्तु। एकः गार्हपत्यः, अन्यः आहवनीयः, अन्यः दक्षिणाग्निः इति त्रयः अग्नयः भवन्ति अस्माकं पुराणानुसारम्। गार्हपत्यः नाम कः इति चेत् गृहपतिः, गृहस्थः यम् अग्निं रक्षति सः अग्निः गार्हपत्यः अग्निः, तस्य कार्यादिनिमित्तं। पुनः अन्यः अग्निः नाम यत्र हवनादिकं कुर्वन्ति सः अग्निः आहवनीयः। आहवनीयः। सो गृहपतिना रक्ष्यमाणः अग्निः गार्हपत्यः। अन्यः अग्निः अस्ति यत्र होमहवनादिकं क्रियते सः अस्ति आहवनीयः। अन्यः एकः अस्ति दक्षिणाग्निः। श्मशाने चितायाः ज्वलनं येन कुर्वन्ति सः अग्निः उच्यते दक्षिणाग्निः। अतः त्रयः अग्नयः, गार्हपत्यः, आहवनीयः, दक्षिणाग्निः। एते त्रयः अग्नयः सन्ति। इदानीं वदन्नस्ति एते पावकाः, तेषां हुतवहः इति एकं नाम अस्ति। हुतवः शब्दस्य कः अर्थः? हुतं वहति इति हुतवहः। सर्वे प्रातःकाले उक्तवान् किल, हविः अत्र दद्मः चेत् तद् कुत्र गच्छति? देवलोकं प्रति गच्छति। कथं गच्छति इति चेत् एकः नयति। कः नयति इति चेत् अग्निः नयति। हुतं वहति, यः वहति सः उच्यते हुतवहः। अग्नेः एकं नाम अस्ति, हुतवहः इति नाम अस्ति। किन्तु इदानीम् अग्नेः तद् नाम अस्ति किल, तद् केवलं नाम अस्ति। वस्तुतः लोके नामानि त्रिविधानि भवन्ति। यौगिकं नाम, रूढं नाम, योगरूढं नाम। स्मरन्तु केवलं यौगिकः शब्दः। यौगिकः शब्दः नाम योगः अस्ति, नाम साक्षात् योगः अस्ति। शब्दस्य किं धातुः अस्ति, अर्थः अस्ति, योगः जातः अस्ति, तस्मात् एकः शब्दः निर्मितः भवति, सः शब्दः यौगिकः। तर्हि कर्मकरः इत्यस्ति, कर्म करोति इति कर्मकरः, सः शब्दः यौगिकः शब्दः अस्ति। अन्ये केचन शब्दाः रूढाः शब्दाः अस्ति। इत्युक्ते अन्यत् किमपि कारणं नास्ति, रूढिः इत्यस्ति। इदानीं सर्वेपि पुरुषाः बहवः, अस्माकं गृहे एकः बालः जायते चेत् रामः इति नामकरणं कुर्वन्ति। किमर्थं? श्रीरामः अस्ति, सः किमर्थं रामः इति चेत् रमन्ते योगिनः अस्मिन् इति रामः। किन्तु अस्माकं गृहस्य बालः अस्ति किल, तस्मिन् योगिनः न रमन्ते। किमर्थम् अहं रामः इति आह्वयामि? एकं रूढं नाम कृतवान् अस्ति। अतः यौगिकं नाम, पुनः रूढं नाम, पुनः एकं भवति योगरूढम् इति। यौगिक अर्थोऽपि अस्ति, रूढिरपि अस्ति। यथा इदानीं पङ्कजम् इत्यस्ति, पङ्कात् जातं पङ्कजं, कमलम् इत्यस्ति। पङ्कजं पङ्कात् जातं कमलं, किन्तु कदाचित् मशकः अपि पङ्कात् जायते, किन्तु मशकं कोऽपि पङ्कजः इति न वदति। कुत्रचित् एकस्मिन् अर्थे रूढं भवति, सः शब्दः योगरूढः इति शब्दः भवति। एवम् इदानीम् एषः अग्निः अस्ति किल, एतस्य अग्नेः
हुतवहः इति नाम अस्ति। स हुतवहः इति शब्दः इदानीं केवलं रूढनाम रूढिशङ्कां वहन् इत्युक्ते तस्य यः अर्थः अस्ति हुतं वहति इति तद् कार्यं सः न करोति। किमर्थं न करोति इति चेत् रावणस्य शासने कोऽपि यज्ञं कर्तुं नार्हति। राक्षसराज्यं यत्र कुत्रापि यज्ञस्य आरम्भं कुर्वन्ति चेत् राक्षसाः आगत्य सर्वं नाशयन्ति। विश्वामित्रः रामः लघुबालकः आसीत्, यज्ञं कर्तुम् आरब्धवान्, राक्षसाः आगत्य नाशितवन्तः किल। अतः कुत्रापि यज्ञाः न भवन्ति, कुत्रापि हुतं न भवति। अतः हुतवः कार्यं नास्ति एव तस्य। तर्हि नाम अस्ति वा नास्ति वा? हुतवः इति नाम अस्ति। किमर्थं नाम अस्ति? रूढिशङ्कया वहति। रूढ्या केवलं तादृशं नाम वहन्तः रूढिशङ्कया हुतवः आख्या। हुतवः नामकं नाम वहन्तः धरन्तः। तर्हि किं कार्यं कुर्वन्ति अग्नयः इदानीम् इति चेत् तस्य गृहे गार्हपत्यपुरोगाः। गार्हपत्यपुरोगाः, पुरोगाः नाम पाकशालाध्यक्षः इत्यर्थः। अग्नयः किं कुर्वन्ति चेत् रावणस्य गृहे पाचकरूपेण कार्यं कुर्वन्तः सन्ति। गार्हपत्यपुरोगाः पाकशालाध्यक्षरूपेण कार्यं वहन्तः तादृशं धुरं पौरोगवधरं, पौरोगवधुरं, पौरोगवः पाकशालाध्यक्षः, तादृशं पौरोगवस्य धुरं कार्यभारम् इदानीं दधते वहन्ति। अतः चन्द्रस्य सा स्थितिः, वायूनाम् एतादृशी स्थितिः, अन्ततो गत्वा अग्नयः सन्ति। अग्नीनां हुतवः इति नाम तु केवलं रूढं नाम, यौगिकः अर्थः नास्ति। हुतं वहति इति हुतवः इति अर्थः नास्ति एव, केवलं रूढिनाम वहन्तः रावणस्य गृहे पाकशालाध्यक्षस्य पाकं वहन्तः सन्ति, पाकशालाध्यक्षपदं वहन्तः सन्ति। किं बहुना अग्रे किं वक्तव्यं, किं वक्तव्यमिति समयः जातः किल। 12:30पर्यन्तं पञ्चनिमेषाः सन्ति। केऽपि प्रश्नाः सन्ति चेत् पृच्छन्तु, अथवा एकं वाक्यं समापयामः, एकं प्रकरणं समाप्तं भवति। किं बहुना अधिकं किं वक्तव्यं? सः एषः रावणः मानुषात् अवमाननम् आगमिष्यति इति अमन्वानः। रावणः चिन्तितवान्। किं चिन्तितवान् इति चेत् मानुषात् अवमाननम् आगमिष्यति इति कदापि न चिन्तितवान्। मानुषात् अवमाननम् आगमिष्यति इति अमन्यमानः, अचिन्तयन्। मन्वानः चिन्तयन्, अमन्वानः अचिन्तयन्। सः चतुराननवरात् किं लब्धवान् इति चेत् तदितरैः अवध्यत्वं। कं वरं प्राप्तवान् इति चेत् मानवेतरैः अवध्यत्वम्। इत्युक्ते मारयितुं कोऽपि शक्नोति चेत् कः शक्नुयात्? मनुष्यः। किन्तु सः 100% जानाति मनुष्याः तं मारयितुं न शक्नुवन्ति इति कृत्वा मानुषेतरैः अवध्यत्वं, तदितरैः अवध्यत्वं चतुराननवरात् लब्ध्वा। कस्य वरात् लब्धवान्? चतुराननः, ब्रह्मा अस्ति किल, अस्य वरात् लब्ध्वा, चतुराननवरात् लब्ध्वा समुद्धतः। इदानीम् अत्यन्तम् उद्धतः, गर्वितः जातः अस्ति। तदनन्तरं सः सम्प्रति सम्प्रहारसमाक्रान्तदिगन्तदन्तावलदन्तकुन्तव्रणकिण स्फुटितवक्षस्थलः। एकः सुन्दरः शब्दः अस्ति। कीदृशः इति चेत् सम्प्रहारसमाक्रान्ताः। सम्प्रहारः नाम युद्धं। सम्प्रहारार्थं आगच्छन्ति के इति चेत् समाक्रान्ताः भवन्ति के इति चेत् दिगन्तदन्तावलाः। ये युद्धादिकं कर्तुम् इच्छन्ति, भवन्तः बाक्सिङ्ग् अभ्यासं कुर्वन्ति किल, तेषां सर्वदा कोऽपि ताडनीयः इति इच्छा भवति। कोऽपि नास्ति चेत् किं कुर्वन्ति? गृहे एकं स्यूतं स्थापयित्वा ताडयन्तः भवन्ति किल। तत् रावणः इदानीं युद्धकुशलः अस्ति,
तदर्थं कोऽपि ताडनीयः। किं करोति इति चेत् दिगन्तदन्तावलाः ये सन्ति, दिग्गजाः, दन्तावलः गजः, दिगन्तदन्तावलाः नाम दिगन्ते विद्यमानाः गजाः, दिगन्तदन्तावलैः सह गत्वा युद्धं कुर्वन्ति। संप्रहारसमाक्रान्ताः, युद्धार्थम् आगताः संप्रहारसमाक्रान्ताः ये दिगन्तदन्तावलाः सन्ति तेषां दन्तकुन्तव्रणितः भवति। गजाः किं कुर्वन्ति, कोऽपि ताडनीयः चेत् तेषां दीर्घाः दन्ताः सन्ति, दन्तैः प्रहरन्ति। ते दन्ताः कीदृशाः इति चेत् कुन्तसदृशाः दन्ताः, दन्तकुन्ताः, कुन्तम् एक आयुधविशेषः, दन्तकुन्ताः सन्ति। दन्तकुन्त तेन रावणस्य वक्षस्थले व्रणाः जाताः भवन्ति। एतत् पौरुषस्य लक्षणं। दिग्गजैः सह युद्धं कृत्वा वक्षस्थलं सर्वं व्रणितमस्ति इत्युक्ते एतत् पौरुषस्य लक्षणम्। अतः संप्रहारसमाक्रान्तदिगन्तदन्तावल दन्तकुन्तेन सह व्रणितः अस्ति। किन्तु इदानीं व्रणः गतः, व्रणः भवति, व्रणः गच्छति चेत् तत्र एकं चिह्नं तिष्ठति कदाचित्, सः उच्यते किणः इति कथ्यते। व्रणकिणः, व्रणस्य चिह्नम्। अतः रावणस्य वक्षस्थले इदानीं सर्वत्र व्रणकिणाः सन्ति। के व्रणकिणान् कृतवन्तः, व्रणान् कृतवन्तः इति चेत् दन्तावलः। कदा इति चेत् संप्रहारार्थं समागतः। संप्रहारसमाक्रान्त दिगन्तदन्तावल दन्तकुन्त किण तेन स्थपुटितवक्षस्थलः। रावणस्य वक्षस्थलं यदस्ति एतदिदानीं स्थपुटितम्, उच्चावचसहितं स्थपुटितं, कुत्रचित् उन्नतं कुत्रचित् न्यूनं। प्रहारः जातः अस्ति किल, तदर्थं कुत्रचित् वक्रं जातमस्ति, एतत् स्थपुटितम् इति कथ्यते। मम पादः इदानीं स्थपुटितः अस्ति, आक्सिडेण्ट् मध्ये मम पादम् इदानीं अहं नष्टं कृतवान् अस्मि, अतः मम पादः स्थपुटितः अस्ति, कुत्रचित् उन्नतं कुत्रचित् वामनं, स्थपुटितम्। रावणस्य वक्षस्थलम् इदानीं कथमस्ति इति चेत् स्थपुटितमस्ति। कथं स्थपुटितम् इति चेत् व्रणकिणैः स्थपुटितमस्ति। अतः संप्रहारसमाक्रान्तदिगन्तदन्तावल दन्तकुन्तव्रणकिणस्थपुटितवक्षस्थलः। तादृशः रावणः इदानीं स्थलकमलिनी वनवारणः इव त्रिलोकीमभिभवति। सः लोकत्रयमपि अभिभवति, आक्रम्यते, आक्रमणं करोति। कथमिति चेत् एकं कमलं वनवारणः कमलिनीमिव, कमलिनी कमलसहित सरोवरः, कमलिनी इति कृते। कमलिनीम् एकः वनगजः यथा करोति तथा कमलिनीं, स्थलकमलिनीं, स्थले विद्यमानम् अथवा विद्यमाना कमलिनीम् एकः वनवारणः इव, वारणः गजः, वनगजः इव त्रिलोकीम् अभिभवन् भवदीयानि ते अस्मान् न जातो किञ्चिदपि जानाति। बहु समीचीनतया एकं वाक्यं वदन्तः सन्ति। कस्यचित् मनसि कोपः जनयितव्यः चेत् अहं वदामि, बालुमहोदयं वदामि, बालुमहोदय संस्कृतकार्यकर्ता, अहं भवतः कार्यकर्ता इत्यपि सः न चिन्तयति इति वदामश्चेत् तस्य कोपः भवति वा न अन्यस्य विषये। एवमेव वदन् अस्ति, भवदीयानि ते अस्मान् सः न जातु परिगणयते। वयं देवाः सर्वे कीदृशाः इति चेत् भवदीय, भवतः जनाः, भवदीयानि ते अस्मान् न जातु जानाति। जातु नाम कदाचित्, कदाचिदपि अस्मान् न जानाति। वयं सर्वे भवदीयाः जनाः इति सः न जानाति एव। एवं वदति चेत् तस्य कोपः भवति वा न वा? मम जनान् पीडयति किल, तर्हि मारयामि इति सः चिन्तयति। भवदीयानि ते अस्मान् जातो न जानाति, कदापि न जानाति एव। अतः किं करणीयं भवता इदानीं झटिति आगत्य आक्षन् स्वीकरणीयमस्ति। अतः सः एषः रावणः मानुषात् अवमाननम् आगमिष्यति इति अमन्वानः तदितरैः अवध्यत्वं चतुराननवरात् लब्ध्वा
समुद्धतः भूत्वा सम्प्रति इदानीं संप्रहार समाक्रांत दिगंत दंतावल दंतकुंत व्रणकिण स्फुटित वक्षस्थलः। सर्वे शब्दाः ज्ञाताः। दीर्घः शब्दः अस्ति। अनन्तरं स्थलकमलिनीं वनवारणः इव। स्थले जातां कमलिनी तादृशकमलिनीं कश्चन वनगजः यथा गृह्णाति तथा वनवारणः इव रावणः त्रिलोकीम् अभिभवन् भवदीयानिति अस्मान् न जातु किञ्चित् अपि जानाति इति एवं निवेदनं कृतवान्। अग्रे किं भवति, किम् उत्तरं वदति इत्यादि श्वः द्रक्ष्यामः। प्रश्नः अस्ति कोऽपि? हुताशनः हुतम् अश्नाति इति हुताशनः। अग्नौ भवति यद् हवनं करोति तत् सः खादति, खादित्वा एव सः नयति। तेन प्रकारेण हुतम् अश्नाति इति हुताशनः, हुतं वहति इति हुतवहः। संस्कृते सर्वेषां शब्दानाम् एवं निष्पत्तिः वक्तुं शक्या। बहूनां शब्दानां, केषाञ्चिदेव संज्ञाशब्दानां न भवति। किम् औट् आफ् इति वदन्ति किल, मैक् इत्यादि रहितं तादृशं वदन्ति। कदाचित् मम चर्चा आसीत्, मम मनसि बहु चिन्ता अभवत्। विश्वासः विश्वासः इति वदन्ति, शब्दस्य व्युत्पत्तिः कथं? जनार्दन हेगडे महोदय इत्यस्य अपि विनोदशीलः। सः वदन्ति, सः विगतः श्वासः यस्य सः विश्वासः, यस्य श्वासः गतः सन्ति सः विश्वासः इत्युक्तवान्। अन्यः उक्तः न न विशेषः श्वासः यस्य सः विश्वासः। अनन्तरम् अस्माकं गुरून् पृष्टवान् सन्ति नागराजमहोदय, सः उक्तवान् एवं कर्तुं शक्यते, विश्वसन्ति जनाः अस्मिन् इति विश्वासः। अस्मिन् जने विश्वासः कर्तुं शक्यते इत्यस्य विश्वासः यथा कथमपि कर्तुं शक्यते। सर्वेषां शब्दानां व्युत्पत्तिः वक्तुं शक्यते इति कृत्वा एकैकापि पुनः न पृच्छतु, मम नाम्नः व्युत्पत्तिः सर्वं न जानामि। लवस्यापि अस्ति, श्वः किञ्चित् द्रष्टव्यमस्ति, विस्मृतं मया, दृष्ट्वा सर्वे भवन्तः सुखिनः भवन्तु वा। सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्।